श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे पञ्चविंशः सर्गः। अवष्टब्धधनुं रामं क्रुद्धं च रिपुघातिनं ददर्शाश्रममागम्य खरः सह पुरःसरैः। तं दृष्ट्वा सशरं चापम् उद्यम्य खरनिस्वनं रामस्याभिमुखं सूतं चोद्यतामित्यचोदयत्। स खरस्याग्नया सूतः तुरंगान् समचोदयत्। यत्र रामो महाबाहुः एको धून्वन् स्थितो धनुः। तं तु निष्पतितं दृष्ट्वा सर्वे ते रजनीचराः नर्दमाना महानादं सचिवाः पर्यवारयन्। स तेषां यातुधानानां मध्ये रथगतः खरः बभूव मध्ये ताराणां लोहिताङ्गइवोदितः। ततः शरसहस्रेण रामम् अप्रतिमौजसम् अर्दयित्वा महानादं ननाद समरे खरः। ततस्तं भीमधन्वानं क्रुद्धाः सर्वे निशाचराः रामं नानाविधैः शस्त्रैः अभ्यवर्षन्त दुर्जयम्। मुद्गरैः पट्टिशैः शूलैः प्रासैः खड्गैः परश्वथैः राक्षसाः समरे रामं निजघ्नुरोषतत्पराः। ते वलाहकसङ्काशाः महानादा महोजसः अभ्यधावन्तकाकुत्स्थं रथैर्वाजिभिरेव च गजैः पर्वतकूटाभैः रामं युद्धे जिघांसवः। ते रामे शरवर्षाणि व्यसृजन् रक्षसां गणाः शैलेन्द्रमिव धाराभिः वर्षमाणा वलाहकाः। स तैः परिवृतो घोरैः राघवो रक्षसां गणैः तानि मुक्तानि शस्त्राणि यातुधानैः स राघवः प्रतिजग्राह विशिखैः नद्योघानिव सागरः। स तैः प्रहरणैर्घोरैः भिन्नगात्रो न विव्यथे रामः प्रदीप्तैर्बहुभिः वज्रैरिव महाचलः। स विद्धः क्षतजादिग्धः सर्वगात्रेषु राघवः बभूव रामः सन्ध्याभ्रैः दिवाकरैवावृतः। विषेदुर्देवगन्धर्वाः सिद्धाश्च परमर्षयः एकं सहस्रैर्बहुभिः तदा दृष्ट्वा समावृतम्। ततो रामः सुसंक्रुद्धः मण्डलीकृतकार्मुकः ससर्ज विशिखान् बाणान् शतशोऽथ सहस्रशः। दुरावारान् दुर्विषहान् कालदण्डोपमान् रणे मुमोच लीलया रामः
कङ्कपत्रान् अजिह्मगान् ते शराः शत्रुसैन्येषु मुक्ता रामेण लीलया आददो रक्षसां प्राणान् पाशाः कालकृता इव भित्वा राक्षसदेहांस्तान् ते शरारुधिराप्लुताः अन्तरिक्षगता रेजुः दीप्ताग्निसमतेजसः असङ्ख्येयास्तु रामस्य सायकाश्चापमण्डलात् विनिष्पेतुरतीवोग्राः रक्षः प्राणापहारिणः तैर्धनूंषि ध्वजाग्राणि वर्माणि च शिरांसि च बाहून् सहस्ताभरणान् ऊरून् करिकरोपमान् चिच्छेद रामः समरे शतशोऽथ सहस्रशः हयान् काञ्चन सन्नाहान् रथयुक्तान् ससारथीन् गजांश्च सगजारोहान् सहयान् सादिनस्तथा पदातीन् समरे हत्वा ह्यनयद्यमसादनम् ततो नाळीकनाराचैः तीक्ष्णाग्रैश्च विकर्णिभिः भीममार्तस्वरं चक्रुः भिद्यमाना निशाचराः तत्सैन्यं निशितैर्बाणैः अर्दितं मर्मभेदिभिः रामेण न सुखं लेभे शुष्कं वनमिवाग्निना केचिद्भीमबलाः शूराः शूलान् खड्गान् परश्वथान् रामस्याभिमुखं गत्वा चिक्षिपुः परमायुधान् तानि बाणैर्महाबाहुः शस्त्राण्यावार्य राघवः जहारसमरे प्राणान् चिच्छेद च शिरोधरान् ते छिन्नशिरसः सेतुः छिन्नवर्मशरासनाः सुपर्णवातविक्षिप्ताः जगत्यां पादपायथा अवशिष्टाश्च ये तत्र विषण्णाश्च निशाचराः खरमेवाभ्यधावन्त शरणार्थं शरार्दिताः तान् सर्वान् पुनरादाय समाश्वास्य च दूषणः अभ्यधावत काकुत्स्थं क्रुद्धो रुद्रमिवान्तकः निवृत्तास्तु पुनः सर्वे दूषणाश्रयनिर्भयाः राममेवाभ्यधावन्त सालतालशिलायुधाः शूलमुद्गरहस्ताश्च चापहस्ता महाबलाः सृजन्तः शरवर्षाणि शस्त्रवर्षाणि संयुगे द्रुमवर्षाणि मुञ्चन्तः शिलावर्षाणि राक्षसाः तद्बभूवाद्भुतं युद्धं तुमुलं रोमहर्षणम् रामस्य च महाघोरं पुनस्तेषां च रक्षसां ते समन्तादभिक्रुद्धाः
राघवं पुनरभ्ययुः तैश्च सर्वादिशो दृष्ट्वा प्रदिशश्च समावृताः राक्षसैरुद्यतप्रासैः शरवर्षाभिवर्षिभिः सकृत्वा भैरवं नादम् अस्त्रं परमभास्वरं संयोजयत गान्धर्वं राक्षसेषु महाबलः ततः शरसहस्राणि निर्ययुश्चापमण्डलात् सर्वादश दिशो बाणैः आवार्यन्त समागतैः नाददानं शरान् घोरान् न मुञ्चन्तं शिलीमुखान् विकर्षमाणं पश्यन्ति राक्षसास्ते शरार्दिताः शरान्धकारमाकाशम् आवृणोत् स दिवाकरम् बभूवावस्थितो रामः प्रवमन्निवतान् शरान् युगपत् पतमानैश्च युगपच्च हतैर्भृशम् युगपत् पतितैश्चैव विकीर्णा वसुधाभवत् निहताः पतिताः क्षीणाः छिन्ना भिन्ना विदारिताः तत्र तत्र स्म दृश्यन्ते राक्षसास्ते सहस्रशः सोष्णीषैरुत्तमाङ्गैश्च साङ्गदैर्बाहुभिस्तथा ऊरुभिर्जानुभिश्छिन्नैः नानारूपविभूषणैः हयैश्च द्विपमुख्यैश्च रथैः भिन्नैरनेकशः चामरैः व्यजनैश्छत्रैः ध्वजैः नानाविधैरपि रामस्य बाणाभिहतैः विचित्रैः शूलपट्टिशैः खड्गैः खण्डीकृतैः प्रासैः विकीर्णश्च परश्वथैः चूर्णिताभिः शिलाभिश्च शरैश्चित्रैरनेकशः विच्छिन्नैः समरे भूमिः विकीर्णाभूद्भयङ्करा इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 25 सर्गः।